संस्कृत EPG पाठशालायां भवतां सर्वेषां हार्दं स्वागतम्। अहं डॉक्टर सतीशः KS श्री लाल बहादुर शास्त्री राष्ट्रीयसंस्कृतविद्यापीठे अद्वैतवेदान्तविभागे सहायक आचार्यः अस्मि। अद्य वयं वेदान्तसारग्रन्थम् अधिकृत्य किञ्चित् पठामः। अद्यतने पाठे वयं वेदान्तसारग्रन्थस्य मङ्गलाचरणं पठामः। एवमेव सदानन्दयतीनां वेदान्तसारग्रन्थकर्तॄणां प्रतिज्ञावाक्यञ्च वयं पठामः। अद्वैतवेदान्ते ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति यः प्रमुखः सिद्धान्तः, इमं सिद्धान्तं विशदयितुं अनेकैः पूर्वाचार्यैः स्वतन्त्रतया अनेके ग्रन्थाः रचिताः। वस्तुतस्तु प्रस्थानत्रयी नाम्ना उपनिषदः, ब्रह्मसूत्राणि, श्रीमद्भगवद्गीतोपनिषत् या वर्तते, इदं तु सर्वं मूलभूतस्रोतः एव। तथापि तत्तत्पूर्वाचार्यैः विषयवैशद्याय स्वतन्त्रतया अनेके ग्रन्थाः रचिताः। तत्र वेदान्तशास्त्रं प्रविविक्षूणां छात्राणां सुलभावबोधाय अद्वैतवेदान्तस्य आरम्भिकस्तरे ग्रन्थद्वयं प्रसिद्धं वर्तते। एकः ग्रन्थः वर्तते वेदान्तपरिभाषा नामकः, यः धर्मराजाध्वरीन्द्रैः रचितः। द्वितीयश्च ग्रन्थः वर्तते प्रकृतः, यः अस्माभिः अद्य अध्येयत्वेन स्वीकृतः वेदान्तसारः नामकः। अस्य वेदान्तसारग्रन्थस्य अध्ययनेन अवश्यं वेदान्तशास्त्रस्य ये प्रमुखाः विषयाः तेषां सर्वेषां सुलभावबोधः अवश्यं भवति इति निश्चप्रचं वक्तुं शक्नुमः। अस्मिन् पाठे एते प्रमुखाः बिन्दवः भविष्यन्ति। वेदान्तसारस्य मङ्गलाचरणम् अद्य प्रमुखतया अस्माभिः अध्येयं। तत्र ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः अद्वैतवेदान्तस्य मुख्यः प्रतिपाद्यः विषयः एकः। अखण्डं सच्चिदानन्दम् इत्यादि श्लोके अखण्डमित्यस्य व्याख्यानं, सच्चिदानन्दम् इति पदस्य व्याख्यानं, अवाङ्मनसगोचरमित्यस्य व्याख्यानम्, एवमेव यः द्वितीयः श्लोकः वर्तते तस्य व्याख्यानम्, उपसंहारश्च इति एते मुख्याः बिन्दवः भविष्यन्ति। इदानीं वयम् अद्वैतवेदान्तस्य मुख्यः यः प्रतिपाद्यविषयः तद्विषये किञ्चित् जानीमः। अद्वैतवेदान्तस्य प्रतिपाद्यविषयः यः मुख्यः, सः एकेनैव वाक्येन वक्तुं शक्यः, यथा ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति। ब्रह्मसत्यम् इत्यस्य अर्थः एकमेवाद्वितीयं यद् ब्रह्म वर्तते, सकलजगत्कारणतया उपनिषत्सु उद्घुष्यमाणं तत् एकमेव, तदेव सत्यं। तर्हि तद्भिन्नं यद्द्वैतं वर्तते जगद्रूपं, तस्य का स्थितिः? तदर्थम् उच्यते जगन्मिथ्या। मिथ्यात्वं नाम ज्ञाननिवर्त्यत्वम्, अनिर्वाच्यत्वम् इति। तत्र मिथ्यात्वस्य बहूनि लक्षणानि पूर्वाचार्यैः कृतानि वर्तन्ते। विद्वान् नामरूपाद्विमुक्तः इत्यादि वाक्यैः बन्धः ज्ञाननिवर्त्यः इत्युच्यते। तस्मात् ज्ञाननिवर्त्यत्वं मिथ्यात्वम् इति मिथ्यात्वस्य लक्षणं पूर्वाचार्यैः स्वीकृतं वर्तते। अतः अद्वैतवेदान्तदृष्ट्या इदं जगत् ज्ञानेन निवर्त्यते। यतोहि नामरूपयोः जगत्स्वरूपत्वात्। नामरूपाद् विमुक्तः इति यथा उच्यते, तदैव अवगम्यते नामरूपात्मकं जगत् ज्ञानेन निवर्त्यते इति। तस्मात् जगन्मिथ्या। तर्हि ब्रह्म यदि एकमेव तदेव सत्यं,
तर्हि तद्भिन्नः जीवः, तस्य का स्थितिः? तदर्थम् उच्यते जीवः ब्रह्मैव न अपरः। अयमात्मा ब्रह्म, तत्त्वमसि इत्यादि वाक्यैः जीवब्रह्मणोः भेदः निराक्रियते। जीवः ब्रह्माभिन्न एव। अयञ्च विषयः अद्वैतवेदान्तस्य मुख्यः प्रतिपाद्यः विषयः। इदानीं वेदान्तसारस्य विषये किञ्चित् वयं जानीमः। अयं वेदान्तसारनामको ग्रन्थः श्रीमद्भिः सदानन्दयतीन्द्रैः विरचितः वर्तते। अद्वैतवेदान्ते प्रविविक्षूणां छात्राणां सुलभावबोधाय अयं ग्रन्थः महदुपकरोति। अस्य वेदान्तसारस्य बह्व्यः टीकाः वर्तन्ते। यद्यपि सरल एव अयं ग्रन्थः, सरला भाषा, सरला शैली, तथापि वैषद्यं कर्तुं यैः इष्टं तैः आचार्यैः अस्य बह्व्यः व्याख्याः निर्मिताः। सदानन्दयतीन्द्राणां समयः ख्रीष्टीय षोडशशताब्दी इति मन्यते। तस्मिन्नेव काले अस्य ग्रन्थस्य एका टीकापि विरचिता। श्रीनृसिंहसरस्वतीपादैः स्वबोधिनी नाम्नी टीका विरचिता। 17 शतके आपोदेवेन बालबोधिनी नाम्नी टीका लिखिता। अयञ्च आपोदेवः न्यायप्रकाशग्रन्थकर्ता मीमांसकः। अस्मिन्नेव काले रामतीर्थनामकैः विद्वन्मनोरञ्जनी नाम्नी टीका अपि विरचिता। केचन विद्वांसः एते रामतीर्थाः मधुसूदनसरस्वतीपादानाम् अद्वैतसिद्धिकाराणां गुरवः इति मन्यन्ते। अद्वैतसिद्धौ श्री मधुसूदनीसरस्वतीपादाः स्वकीये मङ्गलाचरणे लिखन्ति श्रीरामविश्वेश्वरमाधवानाम् इति। तत्र यः श्रीराम इति शब्दः स्वगुरुवाचकः वर्तते, त एव रामतीर्थाः। तैरेव रामतीर्थैः अस्य वेदान्तसारस्य टीका अपि विरचिता इति केचन विद्वांसः स्वीकुर्वन्ति, किन्तु केचन इदं मतं न स्वीकुर्वन्ति। इदानीं वेदान्तसारस्य मङ्गलाचरणं वयं पठामः। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानम् अखिलाधारम् आश्रयेभीष्टसिद्धये इति मङ्गलाचरणं वर्तते। साम्प्रदायिकानां सर्वेषां पूर्वाचार्याणाम् इयं रीतिः यत् ग्रन्थारम्भे तैः सर्वैरपि मङ्गलाचरणं कृतं। मङ्गलाचरणेन ग्रन्थस्य निर्विघ्नपरिसमाप्तिः अभीष्टा वर्तते। न्यायमतेपि अस्मिन् विषये बह्वी चर्चा सञ्जाता। तर्कसङ्ग्रहे दीपिकायां सम्यग्रूपेण चर्चा कृता। कादम्बर्यादिग्रन्थे मङ्गलाचरणं वर्तते, समाप्तिः न दृश्यते। किरणावल्यादिग्रन्थे मङ्गलाचरणं नास्ति, तथापि समाप्तिः दृश्यते। तस्मात् मङ्गलस्य ग्रन्थसमाप्तेः कश्चन सम्बन्धो नास्ति इति पूर्वपक्षम् उद्धृत्य जन्मान्तरीय मङ्गलाचरणेन किरणावल्यादौ समाप्तिः दृष्टा, विघ्नबाहुल्यात् कादम्बर्यादौ समाप्तिः न दृष्टा इत्येवं रूपेण महती चर्चा तत्र सञ्जाता। प्रकृते वेदान्तसारग्रन्थेपि मङ्गलाचरणं यद् वर्तते तद् वस्तुतः ग्रन्थपरिसमाप्त्यर्थमेव इति वक्तुं न शक्यते। अपि तु एतैः वेदान्तसारे यः यः विषयः वक्तव्यः पाठनीयः सः सर्वोऽपि सङ्ग्रहतया प्रथमे मङ्गलाचरणश्लोके देयः इति मत्वा अयं श्लोकः रचितः। वयं यदा इमं श्लोकं पठामः तर्हि अवगम्यते यत् सर्वोऽपि अद्वैतवेदान्तार्थः, अद्वैतवेदान्तशास्त्रार्थः अस्मिन् मङ्गलाचरणे निहितो वर्तते। तत्र इदानीं वयं पठामः अस्य कः भावः इति। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानम् अखिलाधारम् आश्रये अभीष्टसिद्धये इति वर्तते। आत्मानम् आश्रये इति पूर्वमस्माभिः स्वीकर्तव्यम्। अन्यत् सर्वं तस्य विशेषणम्। आत्मनः विशेषणम् अखण्डं सच्चिदानन्दम् इत्यादि। छान्दोग्योपनिषदि 6ष्ठाध्याये तत्त्वमसि इति महावाक्यं वर्तते। जीवब्रह्मणोः अभेदपरकमिदं वाक्यम् अखण्डार्थबोधकमिदं वाक्यं महावाक्यम् इति कथ्यते।
तस्य महावाक्यस्य यः अर्थः स एव अर्थः प्रकृते श्लोकेऽपि सम्यग्रूपेण निरूपितः इति सम्यग्रूपेण अस्माभिः वक्तुं शक्यते। कथं? तत्र तत्त्वमसि इत्यत्र तत्पदं त्वं पदम् असि पदं च वर्तते। तत्पदेन सर्वज्ञत्वादिविशिष्टं ब्रह्म सकलजगत्कारणं च ब्रह्म बोध्यते। त्वं पदेन कर्तृत्वभोक्तृत्वादिविशिष्टः जीवः यः किञ्चिज्ञत्वादिविशिष्टः सः बोध्यते। अनयोः अभेद एव असि इति पदेन बोध्यते। एवञ्च जीवब्रह्म अभेदबोधकं वाक्यं तत्त्वमसि इति महावाक्यं। प्रकृतेऽपि अस्मिन् श्लोके यदा पश्यामः वयं तदा आत्मानमाश्रये इत्यत्र आत्मशब्दः जीवपरकः, अखिलाधारम् इति यद्विशेषणं तत्पदार्थबोधकम्, अन्यत् सर्वम् अखण्डं सच्चिदानन्दम् इति यद्वर्तते तत् जीवेश्वर उपहितचैतन्यं यद्वर्तते अखण्डं तद्बोधकम् असि इति पदवाच्यम्। अभेदबोधकं यत् अनुपहितं चैतन्यं तद्बोधकं वर्तते। पश्यामः इदानीम् आत्मानम् आश्रये। कीदृशम् आत्मानम्? अखण्डम् आत्मानम् आश्रये। अखण्डशब्दः एवमेव सच्चिदानन्दशब्दः अत्र श्रुत्यर्थः निगूढः वर्तते। प्रथमं वयम् अखण्डम् इति शब्दं स्वीकुर्मः। सत्यं ज्ञानम् अनन्तं ब्रह्म इति यद्वाक्यं तैत्तिरीयोपनिषदि वर्तते तस्य वाक्यस्य अनन्तमिति यः शब्दः तस्य व्याख्यानात्मकम् इदं पदम् अखण्डम् इति। तस्मिन्नेव वाक्ये सत्यं ज्ञानम् इति यद्वर्तते तयोः पदयोः व्याख्यानात्मकः अंशः सच्चिदानन्दः इत्यत्र सच्चित् शब्दौ। एवञ्च सत्यं ज्ञानमनन्तं ब्रह्म इति श्रुत्यर्थरूपेण अखण्डं सत् चित् इति शब्दाः प्रयुक्ताः। विज्ञानमानन्दं ब्रह्म इति यद्वाक्यं वर्तते श्रुतौ तस्य व्याख्यानरूपेण वर्तते आनन्दशब्दः प्रकृतश्लोके। एवञ्च अखण्डं सच्चिदानन्दम् इति यत् पदद्वयं प्रकृतश्लोके उपलभ्यते इदं पदद्वयमपि सत्यं ज्ञानमनन्तं ब्रह्म विज्ञानमानन्दं ब्रह्म व्याख्यानरूपम् इति वक्तुं शक्नुमः। तत्र अखण्डम् इत्यस्य अनन्तम् इत्यर्थः स्वीकृतः। तर्हि किं नाम अनन्तत्वम् इत्युक्तौ त्रिविधपरिच्छेदरहितत्वम् इत्यर्थः। त्रिविधपरिच्छेदाः भवन्ति। अखण्डम् इति पदम् इदानीं स्वीकुर्मः। खण्डो नाम परिच्छेदः। स च परिच्छेदः त्रिविधः: देशपरिच्छेदः, कालपरिच्छेदः, वस्तुपरिच्छेदः इति। तत्र अत्यन्ताभावप्रतियोगित्वं देशपरिच्छेदः इत्युच्यते, ध्वंसप्रतियोगित्वं कालपरिच्छेदः इत्युच्यते। एवमेव अन्योन्यभावप्रतियोगित्वं वस्तुपरिच्छेदः इत्युच्यते। देशपरिच्छेदः यथा इदानीम् इदं पुस्तकम् उत्पीठिकायां वर्तते, तर्हि यदा इदं पुस्तकम् उत्पीठिकायां नास्ति तदानीं वदामः उत्पीठिकायां पुस्तकं नास्ति। तर्हि पुस्तकम् अत्र नास्ति इति प्रतीत्या यः अभावः बोध्यते सः अत्यन्ताभावः इत्युच्यते। तस्य अत्यन्ताभावस्य प्रतियोगी पुस्तकं। तच्च पुस्तकम् अत्यन्ताभावप्रतियोगी, तस्मात् देशपरिच्छिन्नं। देशपरिच्छिन्नं नाम अत्र वर्तते तत्र नास्ति, एवञ्च परिच्छेदो जातः। एवमेव वस्तुपरिच्छेदः यथा इदं वस्तु अद्य वर्तते श्वः न भविष्यति अथवा कालान्तरे न भविष्यति इति उत्पत्तिस्थितिविनाशवत्वं यस्य वस्तुनः भवति तद्वस्तु कालपरिच्छिन्नम् इत्युच्यते। यतः यस्य वस्तुनः आदिः वर्तते तस्य अन्तोऽपि अवश्यं भावि। एवञ्च यद्वस्तु वर्तते अर्थात् यस्य वस्तुनः जन्म जातं तस्य ध्वंसोऽपि जायते इति कृत्वा तद्वस्तु ध्वंसप्रतियोगी भविष्यति। तस्मात् ध्वंसप्रतियोगित्वं कालपरिच्छेदः इत्युच्यते। एवमेव इदं वस्तु तन्न, पुस्तकं लेखनी न इत्येवं रूपेण वस्तुनोः मध्ये
भेदः अस्माभिः व्यवह्रियते। तच्च वस्तु भेदप्रतियोगी इत्युच्यते। भेदप्रतियोगित्वमेव वस्तुपरिच्छेदः। एवञ्च एतत् परिच्छेदत्रयरहितं यद्वर्तते तद् ब्रह्म एव अखण्डम् इति सामान्यतया अस्य अखण्डपदस्य अर्थः। ब्रह्म कथं परिच्छेदत्रयरहितं तदपि ज्ञेयमेव। ब्रह्म सकलजगत्कारणम् इति वेदान्तस्य अभिमतं। तर्हि यत् सकलजगत्कारणं तत् सर्वं जगत् व्याप्य तिष्ठति। तस्मात् तद् ब्रह्म अत्र अस्ति तत्र नास्ति इति वक्तुं न शक्यते। ज्यायानाकाशात् इति हि श्रुतिः। तस्मात् ब्रह्मणः अत्यन्ताभावप्रतियोगित्वं वक्तुं न शक्यते। तस्मात् तद् ब्रह्म देशपरिच्छेदरहितम्। एवमेव ब्रह्मणः कालपरिच्छेदोऽपि नास्ति। अजो नित्यः शाश्वतोऽयं पुराणः इति खलु वेदान्तानाम् अभिमतं। तस्मात् आदिमध्यान्तरहितत्वात् ब्रह्मणः कालपरिच्छेदोऽपि नास्ति। तस्मात् कालपरिच्छेदरहितं ब्रह्म। ब्रह्म व्यतिरेकेण द्वितीयं वस्तुएव नास्ति। मृत्योस्स मृत्युमाप्नोति य इह नानेव पश्यति सर्वं खल्विदं ब्रह्म इत्यादि वाक्यैः ब्रह्मणः एकत्वम् अवगम्यते। तस्मात् ब्रह्म वस्तुपरिच्छेदरहितं। तर्हि ब्रह्म त्रिविधपरिच्छेदरहितमिति कृत्वा अखण्डम् इति स्वीक्रियते। इदानीं सच्चिदानन्दम् इति पदस्य अर्थः अस्माभिः अवगन्तव्यः। सत् इत्यस्य अनृतभिन्नम् इत्यर्थः। जगति सर्वेषु वस्तुषु अस्ति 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 इति अस्तित्वबुद्धिः प्रतीयते। इयञ्च अस्तित्वबुद्धिः ब्रह्म सद्रूप अनुगतत्वादेव। ब्रह्म सर्वस्य जगतः कारणं। तस्मात् तस्मिन् कार्ये ब्रह्मणः सद्रूपत्वम् अनुगतं। सत्तानुवेदः इति शास्त्रेषु उच्यते। तस्मादेव सर्वेषु वस्तुषु ब्रह्मणः सद्रूपत्वस्य अनुगमनादेव सत् सत् अस्ति अस्ति इति अनुभूयते। अपि च ब्रह्म ज्ञानरूपं। ज्ञानरूपम् इत्यत्र कदाचित् अयं भ्रमः भवेत्। यथा अयं घटः, इदं पुस्तकम्, इयं लेखनी इत्यादिरूपेण यत् ज्ञानं भवति एवमेव ब्रह्म अपि ज्ञानरूपम् इति कदाचित् मतिः भवेत्। अतः तत् निरासाय किञ्चित् अस्माभिः अवगन्तव्यं। ज्ञानं द्विविधं भवति, नित्यम् अनित्यञ्च इति। नित्यं यज्ञानं ज्ञप्तिः इति उच्यते तदेव आत्मस्वरूपं ज्ञानम्। अस्य घटादिज्ञानवत् जननं मरणं न भवति। घटादिज्ञानवत् जन्म नाशादिकं न भवति। नैयायिकानां मते अयं घटः इत्यादि ज्ञानं भवति तदेव ज्ञानं नित्यम् आत्मरूपं ज्ञानमिति तैः न स्वीक्रियते। अपि च इदं विज्ञानं घटादिज्ञानं तदपि आत्मनिष्ठम् इति वदन्ति। नाम ज्ञानस्य अधिकरणम् आत्मा इति तेषां मतं। किन्तु अस्माभिः पृथक् पृथक् रूपेण ज्ञानं नित्यम् अनित्यम् इति स्वीक्रियते। अनित्यस्य ज्ञानस्य अधिकरणं न आत्मा अपि तु मनसः वृत्तिरेव इदं ज्ञानम् इति अस्माभिः उच्यते। तद्यथा श्रोत्रादिभिः इन्द्रियैः अन्तःकरणं तत्तद्विषयदेशं गत्वा विषयाकारेण परिणमते। स च अन्तःकरणस्य परिणामः वृत्तिः इति उच्यते। तस्यां वृत्तौ प्रतिबिम्बितं विषयावच्छिन्नं चैतन्यं ज्ञानम् इत्युच्यते इति वेदान्तमर्यादा। एवञ्च विषयावच्छिन्नचैतन्यं ज्ञानं। तत्रापि किं जातं? ज्ञानं तु आत्मा एव। तस्य अन्तःकरणस्य या वृत्तिः तस्य इदानीं ज्ञानत्वरूपेण व्यवहारः कथं जातः? चैतन्यवशादेव जातः, चैतन्यप्रतिबिम्बनादेव जातः। तस्मात् अन्तःकरणवृत्तौ ज्ञानत्वोपचारः कृतः। तथा च तज्ज्ञानम् अन्तःकरणपरिणामात्मकम् अनित्यं। वस्तुतस्तु सत्यं ज्ञानमित्यत्र यत् ज्ञानमिति शब्दः प्रयुक्तः स च नित्यज्ञानरूपः। तस्य ज्ञप्तिरेव अर्थः। आत्मरूपं ज्ञानं तद् नित्यम् इति स्वीक्रियते। अपि च नैयायिकानामिव
यदि आत्मा ज्ञानस्य अधिकरणं तदानीं किं भवति इत्युक्ते यदा ज्ञानम् आत्मनि जायते तदानीम् आत्मा चेतनः, यदा ज्ञानम् आत्मनि न जायते तदानीम् आत्मा अचेतनः इति रूपेण आगन्तुकचैतन्यत्वात् आत्मा जडः अपि व्यवह्रियेत। तस्मात् आत्मनः जडत्वनिरासाय नित्यचैतन्यत्वस्वीकारात् आत्मा ज्ञानाधिकरणं न इति वेदान्तिनाम् अभिप्रायः। इदानीं सच्चिदानन्दम् इत्यत्र आनन्दशब्दः व्याख्यायते। विज्ञानमानन्दं ब्रह्म इत्यत्र यः अर्थः स एव अर्थः अत्रापि आनन्दशब्देन स्वीकर्तव्यः। आ समन्तात् नन्दति येन इति आनन्दः, सर्वत्र समृद्धिभावः अनुभूयते, कुत्रापि न्यूनता न दृश्यते, सः आनन्दः। तस्य सुखम् इत्यपि अपरं नाम। सुष्ठु खं यस्मात् तत् सुखम् इति व्युत्पत्तिः। खं शब्दस्य आकाशः अर्थः, तेन पञ्चमहाभूतानि उपलक्षितानि इत्युक्ते येन आकाशादि सर्वं जगत् सुन्दरं प्रसन्नम् अनुभूयते तत् सुखम् इत्यर्थः। तच्च आत्मरूपमेव। तदुक्तं याज्ञवल्क्येन आत्मनस्तु कामाय सर्वं प्रियं भवति इति। अयमेव आनन्दः विषयेन्द्रियसंयोगजन्यरूपेण जायते इव आभाति। तदुक्तं तस्यैव आनन्दस्य अन्यानि भूतानि मात्रामुपजीवन्ति इति। एतावता अखण्डं सच्चिदानन्दम् आत्मानमाश्रये इति तत्त्वं पदार्थयोः ऐक्यरूपः अर्थः अस्माभिः अवगतः। एतावत्पर्यन्तं ब्रह्मणः स्वरूपं विधिमुखेन प्रतिपादितम्। इदानीं तदेव ब्रह्मणः स्वरूपं निषेधमुखेन प्रतिपादयितुम् इदं वाक्यं प्रयुज्यते। अवाङ्मनसगोचरम् इति। नेति नेति अस्थूलमनणु इत्यादि श्रुतीनां यः अर्थः स एव अर्थः अत्र अवाङ्मनसगोचरमिति पदेन ज्ञायते। आत्मा वाण्याः विषयः न भवति, मनसः च विषयः न भवति इत्यर्थः। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इत्यपि श्रुतिः वदति। अत्र कश्चन विचारः भवति। आत्मानं ज्ञातुम् एकमेव प्रमाणं भवति, शब्दप्रमाणं। तं तु औपनिषदं पुरुषं पृच्छामि, आत्मावारे द्रष्टव्यः श्रोतव्यः इत्यादि वाक्येन श्रुतिरेव आत्मज्ञाने प्रमाणम् इति अवगम्यते। तर्हि यदि वाण्याः विषयः आत्मा न भवति, मनसः विषयः आत्मा न भवति, तर्हि कथम् एतादृशानां वाक्यानां प्रामाण्यम् इति कदाचित् संशयः भवति। अत्रोच्यते वाण्याः विषयः आत्मा न भवति, यतो वाचो निवर्तन्ते इत्यस्य अभिप्रायः अयमेव, यत् अभिधावृत्या आत्मा शब्दगोचरो न। वेदान्तवाक्यानि अभिधावृत्या आत्मानं बोधयितुं नार्हन्ति, अपि तु लक्षणया वृत्त्या तु बोधयितुं शक्नुवन्त्येव। एवमेव मनसः विषयः न आत्मा इत्यत्रापि एवमेव अर्थः वक्तव्यः, यत् केवलम् अशुद्धमनसा मलिनमनसा आत्मा न ग्राह्यः, अपि तु शुद्धेन अन्तःकरणेन आत्मा ग्राह्यः। निष्कामकर्मानुष्ठानेन काम्यनिषिद्धयोः वर्जनेन च अन्तःकरणं शुद्धं जायते। तस्मिन् शुद्धे अन्तःकरणे सति आचार्योपदेशे च जाते ज्ञानं समुत्पद्यते। आचार्यवान् पुरुषो वेद शमदमादि संस्कृतं मनः आत्मदर्शने करणम् इत्यादि शास्त्रीयानि वाक्यानि तत्र प्रमाणम्। एवञ्च अवाङ्मनसगोचरः इत्यत्र शास्त्रार्थे न कोऽपि विरोधः। इदानीम् अखिलाधारम् इति पदस्य व्याख्यानं क्रियते। इदञ्च अखिलाधारम् इति पदम् आत्मनः तटस्थलक्षणं बोधयति। एतावत्पर्यन्तम् अखण्डं सच्चिदानन्दम् इत्यादि पदैः आत्मनः स्वरूपलक्षणं बोधितम्। इदानीं तटस्थलक्षणं बोध्यते अखिलाधारम् इत्यनेन। अखिलस्य जगतः आधारम् आत्मानम् आश्रये इत्यर्थः। तात्पर्यं किमित्युक्ते ब्रह्म सकलजगतः उत्पत्तिकारणं स्थितिकारणं लयकारणं च भवति। यथा मृत्
घटस्य उपादानकारणं मृदि एव घटः वर्तते इति कृत्वा घटस्य आधारोऽपि मृदेव, मृदि एव घटो लीयते इति कृत्वा लयकारणमपि मृदेव। तद्वत् ब्रह्म जगतः उपादानकारणं स्थितिकारणं लयकारणञ्च। तस्मादेव उच्यते आत्मानम् अखिलाधारम् इति। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह, यतो वा इमानि भूतानि जायन्ते ये न जातानि जीवन्ति यत्प्रयन्तभिसंविशन्तीति इति ब्रह्म सकलजगदुत्पत्तिस्थितिलयकारणम् इति श्रुत्या उद्घुष्यते। तादृशम् आत्मानम् अखिलाधारं सकलजगदुत्पत्तिकारणम् अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानम् अभीष्टसिद्धये आश्रये इति वाक्यार्थः भवति। आत्मानम् इत्यनेन जीवात्मा अत्र ग्राह्यः, त्वं पदार्थः ग्राह्यः। समस्ते वाक्यार्थे तु जीवब्रह्मणोः ऐक्यरूपः अर्थः स्वीकर्तव्यः। अयञ्च आत्मा यच्चाप्नोति यदादत्ते यच्चात्ति विषयानिह यच्चास्य सन्ततो भावः तस्माद् आत्मेति कीर्त्यते इति सर्वथा संततभावः यस्य सः आत्मा इति उच्यते। तम् आत्मानम् अभीष्टसिद्धये आश्रये। का नाम अभीष्टसिद्धिः? प्रकृतशास्त्रे प्रविविक्षूणां छात्राणाम् अभीष्टं तु इदमेव यत् सुलभेन ज्ञानप्राप्तिः, ज्ञानप्रतिबन्धकानां निवृत्तिः, इदमेव अभीष्टं स्यात्। तस्मात् तदेव अत्र अभीष्टं स्वीक्रियते। ज्ञानप्रतिबन्धकानां निवृत्तिः, ज्ञानप्राप्तौ सौलभ्यं, तत्सिद्धये आत्मानम् आश्रये इत्यर्थः अस्माभिः स्वीकर्तव्यः। तर्हि आश्रये इत्यस्य कः अर्थः? एतावत्पर्यन्तम् अस्माभिः अवगतम् अयञ्चात्मा शुद्धः बुद्धः नित्यः, स च महावाक्यार्थः अखण्डः। तर्हि निर्गुणस्य तस्य कथम् आश्रयत्वम्? आश्रयाश्रयभावो वा अस्मासु ब्रह्मणि च कथं स्यात्? अतः अत्र आश्रये इत्यस्य अनुसन्धानं करिष्ये इत्यर्थः स्वीकर्तव्यः। ब्रह्मणि अनुसन्धानं करिष्ये, ब्रह्मानुसन्धानेनैव ज्ञानस्य दृढीकारः। वेदान्तवाक्यैः श्रवणं कर्तव्यं, मननं कर्तव्यम्, अनन्तरं च निधिध्यासनं कर्तव्यम्। इदं सर्वं मिलित्वा अनुसन्धानम् इत्युच्यते। अतः ब्रह्मणि अनुसन्धानं कर्तव्यं, तदेव अनुसन्धानमत्र आश्रये इत्यनेन द्योतितं वर्तते। एवञ्च प्रकृते श्लोके समस्तः वेदान्तशास्त्रार्थः, जीवब्रह्मणोः ऐक्यरूपः अर्थः, ब्रह्मणः लक्षणं, ब्रह्मज्ञानार्थम् अनुसन्धानस्य उपयोगिता इत्येवं सर्वमपि अत्र प्रतिपादितं वर्तते। अतः अस्माभिः अनेन श्लोकेन सर्वोऽपि वेदान्तार्थः सरलतया सूक्ष्मरूपेण अवगतः इति वक्तुं शक्यते। इदानीं वेदान्तसारग्रन्थस्य द्वितीयं मङ्गलाचरणं पठामः। अर्थतोद्वयानन्दान् अतीतद्वैतभानतः गुरूनाराध्य वेदान्तसारं वक्ष्ये यथामति इति। वेदान्तसारं वक्ष्ये इति प्रतिज्ञा। समस्तस्य वेदान्तशास्त्रस्य यः सारः तं वक्ष्ये इत्यर्थः। वेदान्तसारं वक्ष्ये इत्यत्र कदाचित् अहङ्कारः स्यात्। समस्तस्य वेदान्तशास्त्रस्य सारम् अहं कथं वक्तुं शक्नुयाम् इति कृत्वा स्वयं वदति यथामति इति। यथामति इति पदस्य प्रयोगादेव अवगम्यते। अत्यन्तं विनयान्विताः एते आचार्याः, तस्मात् वदन्ति यथामति इति। यतोहि समस्तस्य ग्रन्थस्य अध्ययनेन वयम् अवगच्छामः यत् सर्वोऽपि वेदान्तार्थः सम्यक् निरूपित एव, तथापि यथामति इति एते वदन्ति इति कृत्वा एते सम्यक् विनयान्विताः इति अवगन्तुं शक्यते। गुरून् आराध्य वेदान्तसारं वक्ष्ये। श्रुतिः वदति यस्य देवे पराभक्तिः यथा देवे तथा गुरौ तस्येते कथिताह्यर्थाः प्रकाशन्ते महात्मनः इति। यस्य यथा देवे भक्तिः तथैव गुरौ अपि भक्तिः यदि स्यात् पराभक्तिः, तर्हि तस्य
गुरुणा अकथिताः अर्थाः अपि बोध्यन्ते, प्रकाशन्ते। यदि तस्य देवे गुरौ च अपरा भक्तिः वर्तते, भक्तिस्तु वर्तते, पराभक्तिर्नास्ति, तर्हि कथिताह्यर्थाः एव तस्मै प्रकाशन्ते इति सामान्यरूपेण अत्र तात्पर्यं। तस्मात् गुरून् आराध्य वेदान्तसारं वक्ष्ये यथामति इति प्रतिज्ञा क्रियते। गुरूणाम् आराधनं कथं स्यात्? स्वयं भगवान् गीताशास्त्रे वदति, तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ते ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः इति। एते च गुरवः अद्वयानन्दाः, नाम्नापि अद्वयानन्दाः, अर्थतोपि अद्वयानन्दाः। अतः उच्यते अर्थतोप्यद्वयानन्दान् इति। अद्वये आत्मनि ये नन्दन्ति सततं ते अद्वयानन्दाः। अर्थतः अपि नाम्ना तु अद्वयानन्दाः सन्ति एव, अर्थतोपि अद्वयानन्दाः। तान् अद्वयानन्दान् स्वगुरून् आराध्य अतीतद्वैतभानतः अद्वयानन्दान्। अर्थतः कथं ते अद्वयानन्दाः भवन्ति? द्वैतभानम् अतिगतं तेषां, तस्मात् ते अतीतद्वैतभानतः अद्वयानन्दाः। यदा ब्रह्मसाक्षात्कारो जातः ततः परं द्वैतभानं न भवति। भानं तु भवति, किन्तु तादात्म्यं न भवति इत्यर्थः। जीवन्मुक्ताः इत्यर्थः। द्वैतत्वेन न प्रतीयते, सर्वं स्वात्मत्वेन प्रतीयते। यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहः कश्योक एकत्वमानुपश्यतः इति श्रुतिः। तस्मात् तान् अद्वयानन्दान् आराध्य, गुरून् आराध्य वेदान्तसारं यथामति वक्ष्ये इति प्रतिज्ञां करोति ग्रन्थकारः श्री सदानन्दतीर्थः। अद्य अस्माभिः अस्मिन् पाठे श्लोकद्वयम् अधीतं। प्रथमश्लोकः अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानम् अखिलाधारम् आश्रये अभीष्टसिद्धये इति। द्वितीयः श्लोकः अर्थतोप्यद्वयानन्दान् अतीतद्वैतभानतः गुरून् आराध्य वेदान्तसारं वक्ष्ये यथामति इति। उभयस्मिन्नपि श्लोके अस्माभिः सम्यग्रूपेण समस्तः वेदान्तार्थः कथं प्रतिपादितः सदानन्दवर्यैः इति अस्माभिः अवगतः। वस्तुतस्तु इदं सर्वं जगत् अस्ति इति प्रतीयते। जगति विद्यमानस्य वस्तुनः ज्ञानं भवति, तत्र आनन्दः अनुभूयते। जगति विद्यमानस्य वस्तुनः नाम वर्तते, किञ्चित् रूपं वर्तते इति सर्वेषाम् अस्माकम् अनुभवः। तत्र अस्ति भाति प्रियं रूपं नाम चेत्यंशपञ्चकम् आद्यं त्रयं ब्रह्मरूपं जगद्रूपं ततोद्वयम्। अस्ति भाति प्रियं सत्यं ज्ञानम् आनन्दम् इदं ब्रह्मरूपं। ब्रह्मणः इदं रूपं सर्वेषु कार्येषु वस्तुषु अनुस्यूततया अनुगतं भवति। यद् दृश्यते रूपं, यद् व्यवह्रियते नाम, तद् वस्तुतः न ब्रह्मरूपम् अपि तु जगद्रूपं मिथ्याभूतम्। अयमेव अर्थः प्रकृतमङ्गलाचरणेन सम्यग्रूपेण ग्रन्थकर्त्रा अभिहितः इति उक्त्वा अस्य पाठस्य अत्रैव उपसंहारं कुर्मः। धन्यवादः।